अथ चतुर्दशोऽध्यायः श्री भगवान उवाच परं भूय प्रवक्ष्यामि यज्ञात्वा मुनयः सर्वे इदं ज्ञानमुपाश्रित्य सर्गे भिनोपजायन्ते मम योनिमहत् ब्रह्मा संभव सर्वभूतानां सर्वयोनिषु कौन्तेय तासां ब्रह्म महद्योनिः अहं बीजप्रदपिता सत्वं रजस्तमयते विबध्नन्ति महाबाहो तत्र सत्वं निर्मलत्वा सुखसंगेन बध्नाते रजोरागात्मकं विद्धे तन्निबध्नाति कौन्तेय तमस्त्वज्ञानजं विद्धे प्रमादालस्य निद्राभिः तत्त्वं सुखे संजयते ज्ञानमावृत्य तु तमः रजस्तमश्चाविभूय रजः सत्त्वं तमश्चैव सर्वद्वारेषु देहेऽस्मिन् ज्ञानं यदा तदा विद्या विवृद्धं सत्त्वमित्युत लोभप्रवृत्तिरारम्भः रजस्येतानि जायन्ते अप्रकाशो प्रवृत्तिश्च तमस्येतानि जायन्ते यदा सत्त्वे प्रवृद्धे तु तदोत्तमविदां लोकान् रजसे प्रलयं गत्वा तथा प्रलीनस्तमसे कर्मण सकृतस्याहुः रजसस्तु फलं दुःखम् सत्त्वात् संजायते ज्ञानम् प्रमादमोहौ तमसः ऊर्ध्वं गच्छन्ति सत्त्वस्थाः जघन्यगुणवृत्तिस्थाः नान्यं गुणेभ्य कर्तारम् गुणेभ्यश्च परं वित्ते गुणानेतानतित्यत्रिन् जन्म मृत्यु जरा दुःखैः अर्जुन उवाच किर्लिङ्गे स्त्रीन् गुणानेता
किमाचार कथम चैता श्री भगवान उवाच प्रकाशं च प्रवृत्तिं च न द्वेष्टि संप्रवृत्तानि उदासीन वदासीनः गुणा वर्तन्त इत्येव मम दुःख सुखं स्वस्थः तुल्य प्रिया प्रियो धीरः मानापमानयोस्तुल्यः सर्वारम्भ परित्यागी मां च यो व्यभिचारेण प्रगुणान् समतीतान् ब्रह्मणो हि प्रतिष्ठाहम् शाश्वतस्य च धर्मस्य ॐ तत्सदयते उपनिषत्सु योगशास्त्रे गुणत्रय विभाग योगो नामा